अष्टत्रिंशदशकः चित्तशुद्धिप्राधान्यम्। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते। अन्तर्मुखो यः स्वशुभेच्छयैव स्वयं विमर्शेन मनोमलानि दृष्ट्वा शमाद्यैर्धुनुते समूलं स भाग्यवान् देवि तव प्रियश्च। न वेदशास्त्राध्ययनेन तीर्थ संसेवया दानतपोव्रतैर्वा शुद्धिं मनो याति तव स्मृतेस्तत् वैषद्यमादर्शवदेति मातः। शुद्धिर्न यज्ञेन यजन् शशाङ्कः पत्नीं गुरोः प्राप भृशं स्मरार्थः। शतक्रतुर्गौतमधर्मपत्नीम् अगाधहल्यां मदनेषु विद्धः। सविघ्नकारी तपसां मुनीनां गतस्पृहं योगिवरं प्रशान्तं हा विश्वरूपं पविना जघान न किञ्चना कार्यमधर्मबुद्धेः। मुनिर्वसिष्ठः खलु तीर्थसेवी तपोनिधिर्गाधिसुतश्च कोपात् उभौ मितशेपतुराढिभावं प्राप्तः किलैको बकतां परश्च। धनानि पृष्टानि गुरून् दातॄन् स्वान् भार्गवान् पुत्रकलत्रभाजः। क्रुद्धाः परं हैहय भूमिपाला न्यपीडयन् कोत्र विशुद्धचित्तः। कुर्यान्न किं लोभहतो मनुष्यो युधिष्ठिराद्या अपि धर्मनिष्ठाः। पितामहं बन्धुजनान् गुरुंश्च रणे निजग्नोः खलु राज्यलोभात्। कृष्णोपदिष्टो जनमेजयस्तु शुद्धान्तरङ्गः पितरं मखेन परीक्षितं पापविमुक्तमार्यं विधायते प्रापयति स्म लोकम्। सदा सदाचाररतो विविक्ते देशे निषन्नश्चरणाम्बुजे ते ध्यायन्नजस्रं निजवासनायो निर्मार्ष्टिसत्त्वन्मयतामुपैति। ज्ञानं न भक्तिर्न तपो न योग बुद्धिर्न मे चित्तजयोऽपि मातः। अन्धं तमोहं प्रविशामि मृत्योः समुद्धरेमं वरदे नमस्ते। ॐ श्रीमात्रे नमः।